अङ्गं हरे कुलकभूषणमाश्रयन्ति वृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम गणदेवताय मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रप प्रणिहितानि गतगतानि मादृशोर्मधुकरीव महोत्पदेया सा मे श्रियम् दिशतु सागरसम्भवाय आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमलङ्गतन्तु केकरस्थितकनी निकपक्ष्मनेत्रम् भूत्यै भवेन्म भुजङ्गशयाङ्गनाय बाग्वन्तरे मधुजितश्रितकौस्तुभेया हरिनीलमणिर्विभाति कामप्रदा भगवतोऽपि कटक्षमाय कल्याण मामहतु मे कमलालयाय का कालाम्बुदालि रसिकैटभारे धरा स्फुरति या टिरङ्गनेव मातुः समस्त जगता महनीय मूर्ति भद्राणि मे दिशतु भागवनन्दनाय प्राक्तम् पदम् प्रथमतः अनुयत् माङ्गल्यभाि मघुमाथिनि मन्मथेन मय्या परेत्तरिह मन्दरमीक्षणामर्थम् मन्दानसं च मकराकरकन्यका श्वामरेन्द्रपद विभ्रमदान दक्षा आनन्दहेतुरधिकम् मुधविद्धिषोऽपिश निषीदतु मयि क्षणमीक्षणार्थीवरोदर सहोदरमिन्दिरा ष्टा विशिष्टमतयोऽपि नरायया दृष्टा श्रीविष्टपपदम् सुलभम् लभते दृष्टिस्प्रदुष्टकमलोदरदीप्तिरिष्टा पुष्टिम् कृपिष्ट मम पुष्करविष्टराय त्यातयानुपवनो द्रविणाम्बुधारा अस्मिन् न किञ्चन विहङ्गशिशो विशन्ने दुष्कर्म धर्ममपनीय चिराय दूरौ नारायणप्रणयिनी नयन हरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्मै नमस्त्रिभुवनैक गुरोस्तरुण्ये श्रुत्यै समोऽस्तु शुभकर्मफलप्रसूत्यै फलप्रसूत्यये प्रत्यये नमोऽस्तु रमणे अरुणाश्रयाये शक्त्यै नमोऽस्तु शतपत्र निकेतनाये पुष्टै नमोऽस्तु पुरुषोत्तमवल् नमोऽस्तु नालिकनिभा नमोस्तु सोमामृतसोदराय नमोऽस्तु नारायण वल्लभाय नमोस्तु हेमाम्बुजपीठकायै नमोस्तु भूमण्डलनायिकायै नमोऽस्तु देवा हृदयापराय शाङ्गायुध वल्लभाय नमोस्तु देवै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसि स्थिताय नमोऽस्तु लक्ष्मै कमनादयायै ये नमोऽस्तु नमोद वल्लभ नमोस्तु कान्त्यै कमलेक्षणाय नमोस्तु भूत्यै भुवनप्रसूत्यै नमोस्तु देवाभिरचितायै नमोस्तु नन्दात्मजवल्लभा सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्य भवानि सरोरुहाणि तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशम् कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदा सन्तनोति वचनागमानसै त्वा मुरारिहृदयेष्वीं भजे सरसि जनयने सरोजहस्ते भवरतमां शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीरमह्यम् दिग्हस्तिविक्कनकुम्भमुखावसृष्ट सर्वाहिनी विमलचारुजलाप्लुताङ्गी नमामि जगता लोकाधिनाथगृहिणी अमृताभिपुत्री कमले कमलाक्षबल्लभे त्वम् करुणापूरतरङ्गितैरपाङ्गै अवलोकयमा प्रथमम् पात्रमकृत्रिमम् द्रया स्तुवन्ति ये स्तुतिभिरमीभिरन्वहम् त्रयीमयीम् त्रिभुवनमातरम् रमा गुणाधिक गुरुतरभाग्यभालिनाय भवन्ति ते भुवि बुधभाविताशयामग भवन्ति ते भुवि बुधभाविताशया